नमस्कार। आज हम महाविद्या दिग्बंधन मंत्र की पाठ को लेकर आए हैं। शास्त्रों के मुताबिक महाविद्या दिग्बंधन मंत्र की पाठ प्रतिदिन करने से या सुनने से ही न सिर्फ घर में सुख शांति आती है, बल्कि चारों दिशाओं को दिग्बंधित कर आने वाले किसी भी तरह के संकट को दूर कर देती है। लंबे समय से चली आ रही बीमारियां, भूत प्रेत, मानहानि, बुरी घटनाएं, गृह कलेश, शनि या राहु का बुरा दुष्प्रभाव, बेरोजगारी, तनाव जैसी समस्याएं इस मंत्र को नित्य सुनने मात्र से दूर होती है। 10 महाविद्या दिग्बंधन मंत्र को प्रतिदिन सुनने से कॉन्फिडेंस लेवल में वृद्धि होती है। साहस, धन, स्वास्थ्य और समृद्धि तो मिलती ही है, शत्रु बाधाएं भी दूर होती है। तो प्रस्तुत है महाविद्या दिग्बंधन मंत्र। ॐ ऐं ह्रीं क्लीं कुलकरीं गोत्रकरीं धनकरीं पुष्टिकरीं वृद्धिकरीं हलाकरीं सर्वशत्रुक्षयकरीं उत्साहकरीं बलवर्धिनीं सर्ववज्रकायचित्तां सर्वग्रहोत्पाटिनीं पुत्रपौत्राभिवृद्धिनीं आयुरारोग्य ऐश्वर्याभिवृद्धिनीं सर्वभूतस्तम्भिनीं द्राविणीं मोहिनीं सर्वाकर्षणीं सर्वलोकवशङ्करीं सर्वराजवशङ्करीं सर्वयन्त्रमन्त्रप्रभेदिनीं एकाहिकं द्व्याहिकं त्र्याहिकं चातुर्धिकं पाञ्चाहिकं सप्ताहिकम् आर्धमासिकं मासिकं चातुर्धमासिकं षड्मासिकं संवत्सरिकं वैजयतिकं पैत्तिकं वातिकं श्मेष्टिकं सन्निपातिकं कुष्ठरोग जठररोग मुखरोग गण्डरोग प्रमेहरोग शुक्ला विषाक्षरकरीं विस्फोटकविनाशाय स्वाहा। ॐ वेतालादिज्वर रात्रिज्वर दिवसज्वर अग्निज्वर प्रत्याग्रिज्वर राक्षसज्वर पिशाचज्वर ब्रह्मराक्षसज्वर प्रस्वेद्वहज्वर विषमज्वर त्रिपुत्ररज्वर मायाज्वर अभिचारिकज्वर अविष्टज्वर स्मरादिज्वर दृष्टिज्वर प्रमोगादिविनाशाय स्वाहा। सर्वव्याधिविनाशाय स्वाहा। सर्वशत्रुविनाशाय स्वाहा। ॐ अक्षशूल कुक्षशूल कर्णशूल घ्राणशूल दरशूल गलशूल गण्डशूल पादशूल पादार्धशूल सर्वशूलान् विनाशाय स्वाहा। ॐ सर्वशत्रुविनाशाय स्वाहा। सर्वविस्फोटय सर्वक्लेशविनाशाय स्वाहा। ॐ आत्मरक्षा ॐ परमात्मरक्षा मित्ररक्षा अग्निरक्षा प्रत्याग्निरक्षा परगतिवातरक्षा तेषां सकलबन्धाय स्वाहा। ॐ हरदेहिनि स्वाहा। ॐ इन्द्रदेहिनि स्वाहा। ॐ स्वस्व ब्रह्मदण्ड विश्रामय विश्रामय विष्णुदण्डम्। ॐ ज्वर ज्वरेश्वर कुमारदण्डं हिलिमिलिदायादण्डं नित्यं नित्यं विश्रामय विश्रामय वारिणीं शूलिनी गारुडी स्वाहा। रक्षां स्वाहा। गङ्गादिपूलिने जाता पर्वते च वनान्तरे रुद्रस्य हृदये जाता विद्याहं कामरूपिणीम्। ॐ ज्वल ज्वल देहस्य देहेन सकलो पिङ्गिली कटिमपुरी किलि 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 महादण्डकुमारदण्ड नृत्य नृत्य विष्णुवदिनी हंसिनी शङ्खिनी चक्रिणी गदिनी शूलिनी रक्ष रक्ष स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रं ह्रः क्रां क्रीं क्रूं क्रैं क्रैं क्रौं क्रौं क्रैं क्रः कं खं गं घं गं गं चं छं जं झं त्रं टं टं ढं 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 नं तं थं दं दं धं नं पं फं बं भं। मं यं रं लं वं शं सं सं हुं क्षं स्वाहा। ॐ सिद्ध्यै नमः। ॐ ह्रां ह्रां स्वाहा ह्रीं ह्रीं स्वाहा ह्रूं ह्रूं स्वाहा ह्रीं ह्रीं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रौं ह्रौं स्वाहा रः रः स्वाहा क्रां क्रां स्वाहा क्रीं क्रीं स्वाहा क्रूं क्रूं स्वाहा क्रैं क्रैं स्वाहा क्रैं क्रैं स्वाहा क्रौं क्रौं स्वाहा क्रौं क्रौं स्वाहा क्रं क्रं स्वाहा क्रः क्रः स्वाहा कं कं स्वाहा खं खं स्वाहा गं गं स्वाहा घं घं स्वाहा डं डं स्वाहा चं चं स्वाहा छं छं स्वाहा जं जं स्वाहा झं झं स्वाहा त्रं त्रं स्वाहा टं टं स्वाहा ठं ठं स्वाहा डं डं स्वाहा ढं ढं स्वाहा नं नं स्वाहा तं तं स्वाहा थं थं स्वाहा दं दं स्वाहा धं धं स्वाहा नं नं स्वाहा पं पं स्वाहा फं फं स्वाहा बं बं स्वाहा भं भं स्वाहा मं मं स्वाहा यं यं स्वाहा रं रं स्वाहा लं लं स्वाहा वं वं स्वाहा शं शं स्वाहा शं शं स्वाहा सं सं स्वाहा हं हं स्वाहा क्षं क्षं स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ लेशाय स्वाहा। गणेश्वराय स्वाहा। ॐ दुर्गे महाशक्तिकभूतप्रेतपिशाच राक्षसा ब्रह्मराक्षस सर्ववेताल वृष्टिकादिविभिन्न विनाशाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रं स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रों क्रः स्वाहा। ब्रं ब्रह्मणे स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। मं मङ्गलाय स्वाहा। बुं बुधाय स्वाहा। ब्रुं बृहस्पतये स्वाहा। शुं शुक्राय स्वाहा। हं शनिश्चराय स्वाहा। रां राहवे स्वाहा। कें केतवे स्वाहा। महाशान्तिकभूतप्रेतपिशाच राक्ष ब्रह्मराक्षसवेताल भ्रष्टकभयविनाशाय स्वाहा। सिंध सिंधु सिंहशार्दूल गजेन्द्रग्रहान् व्याघ्रादि मृगान् बध्नामि स्वाहा। शस्त्रं बध्नामि स्वाहा। अस्त्रं बध्नामि स्वाहा। आशां बध्नामि स्वाहा। सर्व बध्नामि स्वाहा। सर्वजन्तून् बध्नामि स्वाहा। बन्ध बन्ध मोचनं कुरु कुरु स्वाहा। ॐ नमो भगवते रुद्राय महेन्द्राति रुद्रावताराय हेमवर्णं वज्रहस्तं परिवारसहितं इन्द्रदेवाधिपति इन्द्रमण्डलं बध्नामि स्वाहा। ॐ ऐन्द्रमण्डलबन्धबन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय आग्नेयदिशायां मार्जाररूढं शक्तिहस्तं परिवारसहितं दिग्देवताधिपतिमग्निमण्डलं बध्नामि स्वाहा। ॐ अग्निमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय दक्षिणदिशायां महिषासुररुणं कृष्णवर्णं दण्डहस्तं परिवारसहित दिग्देवताधिपतिं यममण्डलं बध्नामि स्वाहा। ॐ यममण्डलं बध्न बध्न रक्ष माचल माचल माक्रम्य। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो गणेश्वराय स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वरुणमण्डल बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं वाग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायव्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं दिग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ अग्नेयदिशायां कूर्मारूढं लोकभाण्डं परिगजतहस्तं परिवारसहितं दिग्देवताधिपतिं पातालमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। पातालमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ दुर्गे महाशान्तिकभूतप्रेतपिशाच राक्षस वेतालवृष्टिकादिभिः विनाशाय स्वाहा। पूर्वदिशायां वज्रमैकनाम राक्षस्य वज्रकस्यादि कोटिसहस्रपिशाच दिशाबन्धनं स्वाहा। अस्त्राय फट स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। आग्नेयदिशायाम् अग्निज्वालो नाम राक्षस्य एताग्निज्वालातिष्ठादि कोटिसहस्रपिशाच दिशं बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोकी नाम राक्षस्तैका पिङ्गलाषाष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। वरुणमण्डलं बध्न बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं दिग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायवण्डलं बध्न बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं वाग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ अग्नेयदिशाग्निज्वालो नाम राक्षसग्निज्वालस्य कोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोको नाम राक्षस्य पिङ्गलस्य दशकोटिसहस्रपिशाचस्य दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋतदिशायां मरीचिको नाम राक्षसस्य मारिकष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ पश्चिमदिशायां मकरो नाम राक्षस्य मकरस्यादिकोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ वायव्यदिशायां तक्षको नाम राक्षस्य तक्षकस्य कोटिसहस्रपिशाच दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ उत्तरदिशायां महाभीमो नाम राक्षस्य भीमस्या दशकोटिसहस्रस्य पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ ईशान्यदिशायां भैरवो नाम राक्षस्य दोटिसहस्रस्य पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ ब्रह्मदिशायां ब्रह्मरूपो नाम राक्षस्य ब्रह्मरूपस्य कोटिसहस्रपिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय स्वाहा। ॐ नमः महाशक्ति भूतप्रेतपिशाच राक्षस ब्रह्म राक्षस वेताल वृष्टक भय विनाशाय स्वाहा। ॐ शिखाया मे क्लीं ब्रह्माणि रक्षतु। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। शिरो मे रक्षतु महेश्वरी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ भुजो रक्षतु सर्वाणि। ॐ ह्रां ह्रीं व्रीं क्लीं क्षौं हुं फट् स्वाहा। ॐ उदरे रक्षतु रुद्राणि। ॐ ह्रां ह्रीं ह्रूं व्लीं क्षौं हुं फट् स्वाहा। ॐ जङ्घे रक्षतु नारसिंही। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ पादौ रक्षतु महालक्ष्मी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ सर्वाङ्गे रक्षतु सुन्दरी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। परिणामे महाविद्या महादेवस्य सन्निधौ एकविंशतिवारं वा पठित्वा सिद्धिमाप्नुयात्। स्त्रियो वा पुरुषो वापि पापं भस्म समाचरेत्। दुष्टानां मारणं चैव सर्वग्रहनिवारणं। सर्वकार्येषु सिद्धिः स्यात् प्रेषशान्तिर्विशेषतः। ॐ विशेषता ॐ नमः इति। ॐ ऐं ह्रीं क्लीं कुलकरीं गोत्रकरीं धनकरीं पुष्टिकरीं वृद्धिकरीं हलाकरीं सर्वशत्रुक्षयकरीं उत्साहकरीं बलवर्धिनीं सर्ववज्रकायचित्तां सर्वग्रहोत्पाटिनीं पुत्रपौत्राभिवृद्धिनीं आयुरारोग्य ऐश्वर्याभिवृद्धिनीं सर्वभूतस्तम्भिनीं द्राविणीं मोहिनीं सर्वाकर्षणीं सर्वलोकवशङ्करीं सर्वराजवशङ्करीं सर्वयन्त्रमन्त्रप्रभेदिनीं एकाहिकं द्व्याहिकं त्र्याहिकं चातुर्धिकं पाञ्चाहिकं सप्ताहिकम् आर्धमासिकं मासिकं चातुर्धमासिकं षड्मासिकं संवत्सरिकं वैजयतिकं पैत्तिकं वातिकं श्मेष्टिकं सन्निपातिकं कुष्ठरोग जठररोग मुखरोग गण्डरोग प्रमेहरोग शुक्ला विषाक्षरकरीं विस्फोटकविनाशाय स्वाहा। ॐ वेतालादिज्वर रात्रिज्वर दिवसज्वर अग्निज्वर प्रत्याग्रिज्वर राक्षसज्वर पिशाचज्वर ब्रह्मराक्षसज्वर प्रस्वेद्वहजर विषमज्वर त्रिपुत्ररज्वर मायाज्वर अभिचारिकज्वर अविष्टज्वर स्मरादिज्वर दृष्टिज्वर प्रमोगादिविनाशाय स्वाहा। सर्वव्याधिविनाशाय स्वाहा। सर्वशत्रुविनाशाय स्वाहा। ॐ अक्षशूल कुक्षशूल कर्णशूल घ्राणशूल दरशूल गलशूल गण्डशूल पादशूल पादार्धशूल सर्वशूलान् विनाशाय स्वाहा। ॐ सर्वशत्रुविनाशाय स्वाहा। सर्वविस्फोटय सर्वक्लेशविनाशाय स्वाहा। ॐ आत्मरक्षा ॐ परमात्मरक्षा मित्ररक्षा अग्निरक्षा प्रत्याग्निरक्षा परगतिवातरक्षा तेषां सकलबन्धाय स्वाहा। ॐ हरदेहिनि स्वाहा। ॐ इन्द्रदेहिनि स्वाहा। ॐ स्वस्वब्रह्मदण्ड विश्रामय विश्रामय विष्णुदण्डम्। ॐ ज्वरज्वरेश्वर कुमारदण्डं हिलिमिलिदायादण्डं नित्यं नित्यं विश्रामय विश्रामय वारिणीं शूलिनी गारुडी स्वाहा रक्षां स्वाहा। गङ्गादिपूलिने जाता पर्वते च वनान्तरे रुद्रस्य हृदये जाता विद्याहं कामरूपिणीम्। ॐ ज्वल ज्वल देहस्य देहेन सकलो पिङ्गिली कटी मपुरी किलि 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 महादण्डकुमारदण्ड नृत्य नृत्य विष्णुवदिनी हंसिनी शङ्खिनी चक्रिणी गदिनी शूलिनी रक्ष रक्ष स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रं ह्रः क्रां क्रीं क्रूं क्रैं क्रैं क्रौं क्रौं क्रैं क्रः कं खं गं घं गं गं चं छं जं झं त्रं टं टं ढं डं ढं नं तं थं दं दं धं नं पं फं बं भं मं यं रं लं वं शं सं सं हुं क्षं स्वाहा। ॐ सिद्ध्यै नमः। ॐ ह्रां ह्रां स्वाहा ह्रीं ह्रीं स्वाहा ह्रूं ह्रूं स्वाहा ह्रीं ह्रीं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रं ह्रं स्वाहा रः रः स्वाहा क्रां क्रां स्वाहा क्रीं क्रीं स्वाहा क्रूं क्रूं स्वाहा क्रैं क्रैं स्वाहा क्रैं क्रैं स्वाहा क्रौं क्रौं स्वाहा क्रौं क्रौं स्वाहा क्रं क्रं स्वाहा क्रः क्रः स्वाहा कं कं स्वाहा खं खं स्वाहा गं गं स्वाहा घं घं स्वाहा डं डं स्वाहा चं चं स्वाहा छं छं स्वाहा जं जं स्वाहा झं झं स्वाहा त्रं त्रं स्वाहा टं टं स्वाहा ठं ठं स्वाहा डं डं स्वाहा ढं ढं स्वाहा नं नं स्वाहा तं तं स्वाहा थं थं स्वाहा दं दं स्वाहा धं धं स्वाहा नं नं स्वाहा पं पं स्वाहा फं फं स्वाहा बं बं स्वाहा भं भं स्वाहा मं मं स्वाहा यं यं स्वाहा रं रं स्वाहा लं लं स्वाहा वं वं स्वाहा शं शं स्वाहा शं शं स्वाहा सं सं स्वाहा हं हं स्वाहा क्षं क्षं स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ लेशाय स्वाहा। गणेश्वराय स्वाहा। ॐ दुर्गे महाशक्तिकभूतप्रेतपिशाच राक्षसा ब्रह्मराक्षस सर्वभेताल वृष्टिकादिविभिन्न विनाशाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रं स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ब्रं ब्रह्मणे स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। मं मङ्गलाय स्वाहा। बुं बुधाय स्वाहा। ब्रुं बृहस्पतये स्वाहा। शुं शुक्राय स्वाहा। हं शनिश्चराय स्वाहा। रां राहवे स्वाहा। कें केतवे स्वाहा। महाशान्तिकभूतप्रेतपिशाच राक्ष ब्रह्मराक्षसवेताल भ्रष्टकभयविनाशाय स्वाहा। सिन्ध सिन्धु सिंहशार्दूल गजेन्द्रग्रहान् व्याघ्रादि मृगान् बध्नामि स्वाहा। शस्त्रं बध्नामि स्वाहा। अस्त्रं बध्नामि स्वाहा। आशां बध्नामि स्वाहा। सर्व बध्नामि स्वाहा। सर्वजन्तून् बध्नामि स्वाहा। बन्ध बन्ध मोचनं। कुरु कुरु स्वाहा। ॐ नमो भगवते रुद्राय महेन्द्राति रुद्रावताराय हेमवर्णं वज्रहस्तं परिवारसहितम् इन्द्रदेवाधिपति इन्द्रमण्डलं बध्नामि स्वाहा। ॐ ऐन्द्रमण्डलबन्धबन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय आग्नेयदिशायां मार्जाररूढं शक्तिहस्तं परिवारसहितं दिग्देवताधिपतिमग्निमण्डलं बध्नामि स्वाहा। ॐ अग्निमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय दक्षिणदिशायां महिषासुररुणं कृष्णवर्णं दण्डहस्तं परिवारसहित दिग्देवताधिपतिं यममण्डलं बध्नामि स्वाहा। ॐ यममण्डलं बध्न बध्न रक्ष माचल माचल माक्रम्य। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो गणेश्वराय स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वरुणमण्डल बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं वाग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायव्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं दिग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ अग्नेयदिशायां कूर्मारूढं लोकभाण्डं परिगजतहस्तं परिवारसहितं दिग्देवताधिपतिं पातालमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। पातालमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ दुर्गे महाशान्तिकभूतप्रेतपिशाच राक्षस वेतालवृष्टिकादिभिः विनाशाय स्वाहा। पूर्वदिशायां वज्रमैकनाम राक्षस्य वज्रकस्यादि कोटिसहस्रपिशाच दिशाबन्धनं स्वाहा। अस्त्राय भट स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। आग्नेयदिशायाम् अग्निज्वालो नाम राक्षस्य एताग्निज्वालातिष्ठादि कोटिसहस्रपिशाच दिशं बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोकी नाम राक्षस्तैका पिङ्गलाष्टाष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बध्न रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्राः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। वरुणमण्डलं बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य माक्रम्य। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्राः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं दिग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायवण्डलं बध्नबन्ध रक्ष रक्ष माचल माचल्य माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्राः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं वाग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्राः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ अग्नेयदिशाग्निज्वालो नाम राक्षस्यग्निज्वालस्य कोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोको नाम राक्षस्य पिङ्गलस्य दशकोटिसहस्रपिशाचस्य दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋत्यदिशायां मरीचिको नाम राक्षसस्य मारिकष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ पश्चिमदिशायां मकरो नाम राक्षस्य मकरस्यादिकोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ वायव्यदिशायां तक्षको नाम राक्षस्य तक्षकस्य कोटिसहस्रपिशाच दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ उत्तरदिशायां महाभीमो नाम राक्षस्य भीमस्या दशकोटिसहस्रस्य पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ ईशान्यदिशायां भैरवो नाम राक्षस्य दोटिसहस्रस्य पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ ब्रह्मदिशायां ब्रह्मरूपो नाम राक्षस्य ब्रह्मरूपस्य कोटिसहस्रपिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय स्वाहा। ॐ नमः महाशक्ति भूतप्रेतपिशाच राक्षस ब्रह्म राक्षस वेताल वृष्टक भय विनाशाय स्वाहा। ॐ शिखाया मे क्लीं ब्रह्माणि रक्षतु। ॐ ह्रां ह्रीं ह्रीं व्लीं क्षौं हुं फट् स्वाहा। शिरो मे रक्षतु महेश्वरी। ॐ ह्रां ह्रीं ह्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ भुजो रक्षतु सर्वाणि। ॐ ह्रां ह्रीं ह्रीं क्लीं क्षौं हुं फट् स्वाहा। ॐ उदरे रक्षतु रुद्राणि। ॐ ह्रां ह्रीं ह्रूं व्लीं क्षौं हुं फट् स्वाहा। ॐ जङ्घे रक्षतु नारसिंही। ॐ ह्रां ह्रीं ह्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ पादौ रक्षतु महालक्ष्मी। ॐ ह्रां ह्रीं ह्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ सर्वाङ्गे रक्षतु सुन्दरी। ॐ ह्रां ह्रीं ह्रीं व्लीं क्षौं हुं फट् स्वाहा। परिणामे महाविद्या महादेवस्य सन्निधौ एकविंशतिवारं वा पठित्वा सिद्धिमाप्नुयात्। स्त्रियो वा पुरुषो वापि पापं भस्म समाचरेत्। दुष्टानां मारणं चैव सर्वग्रहनिवारणं। सर्वकार्येषु सिद्धिः स्यात् प्रेषशान्तिर्विशेषतः। ॐ विशेषता ॐ नमः इति। ॐ ऐं ह्रीं क्लीं कुलकरीं गोत्रकरीं धनकरीं पुष्टिकरीं वृद्धिकरीं हलाकरीं सर्वशत्रुक्षयकरीं उत्साहकरीं बलवर्धिनीं सर्ववज्रकायचित्तां सर्वग्रहोत्पाटिनीं पुत्रपौत्राभिवृद्धिनीं आयुरारोग्य ऐश्वर्याभिवृद्धिनीं सर्वभूतस्तम्भिनीं द्राविणीं मोहिनीं सर्वाकर्षणीं सर्वलोकवशङ्करीं सर्वराजवशङ्करीं सर्वयन्त्रमन्त्रप्रभेदिनीं एकाहिकं द्व्याहिकं त्र्याहिकं चातुर्धिकं पाञ्चाहिकं सप्ताहिकम् आर्धमासिकं मासिकं चातुर्धमासिकं षड्मासिकं संवत्सरिकं वैजयतिकं पैत्तिकं वातिकं श्मेष्टिकं सन्निपातिकं कुष्ठरोग जठररोग मुखरोग गण्डरोग प्रमेहरोग शुक्ला विषाक्षरकरीं विस्फोटकविनाशाय स्वाहा। ॐ वेतालादिज्वर रात्रिज्वर दिवसज्वर अग्निज्वर प्रत्याग्रिज्वर राक्षसज्वर पिशाचज्वर ब्रह्मराक्षसज्वर प्रस्वेद्वहज्वर विषमज्वर त्रिपुत्ररज्वर मायाज्वर अभिचारिकज्वर अविष्टज्वर स्मरादिज्वर दृष्टिज्वर प्रमोगादिविनाशाय स्वाहा। सर्वव्याधिविनाशाय स्वाहा। सर्वशत्रुविनाशाय स्वाहा। ॐ अक्षशूल कुक्षशूल कर्णशूल घ्राणशूल दरशूल गलशूल गण्डशूल पादशूल पादार्धशूल सर्वशूलान् विनाशाय स्वाहा। ॐ सर्वशत्रुविनाशाय स्वाहा। सर्वविस्फोटय सर्वक्लेशविनाशाय स्वाहा। ॐ आत्मरक्षा ॐ परमात्मरक्षा मित्ररक्षा अग्निरक्षा प्रत्याग्निरक्षा परगतिवातरक्षा तेषां सकलबन्धाय स्वाहा। ॐ हरदेहिनि स्वाहा। ॐ इन्द्रदेहिनि स्वाहा। ॐ स्वस्व ब्रह्मदण्ड विश्रामय विश्रामय विष्णुदण्डम्। ॐ ज्वर ज्वरेश्वर कुमारदण्डं हिलिमिलिदायादण्डं नित्यं नित्यं विश्रामय विश्रामय वारिणीं शूलिनी गारुडी स्वाहा। रक्षां स्वाहा। गङ्गादिपूलिने जाता पर्वते च वनान्तरे रुद्रस्य हृदये जाता विद्याहं कामरूपिणीम्। ॐ ज्वल ज्वल देहस्य देहेन सकलो पिङ्गिली कटिमपुरी किलि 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 महादण्ड कुमारदण्ड नृत्य नृत्य विष्णुवदिनी हंसिनी शङ्खिनी चक्रिणी गदिनी शूलिनी रक्ष रक्ष स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रं ह्रः क्रां क्रीं क्रूं क्रैं क्रैं क्रौं क्रौं क्रैं क्रः कं खं गं घं गं गं चं छं जं झं त्रं टं टं ढं डं ढं नं तं थं दं दं धं नं पं फं बं भं मं यं रं लं वं शं सं सं हुं क्षं स्वाहा। ॐ सिद्ध्यै नमः। ॐ ह्रां ह्रां स्वाहा ह्रीं ह्रीं स्वाहा ह्रूं ह्रूं स्वाहा ह्रीं ह्रीं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रीं ह्रीं स्वाहा ह्रौं ह्रौं स्वाहा ह्रं ह्रं स्वाहा रः रः स्वाहा क्रां क्रां स्वाहा क्रीं क्रीं स्वाहा क्रूं क्रूं स्वाहा क्रैं क्रैं स्वाहा क्रैं क्रैं स्वाहा क्रौं क्रौं स्वाहा क्रौं क्रौं स्वाहा क्रं क्रं स्वाहा क्रः क्रः स्वाहा कं कं स्वाहा खं खं स्वाहा गं गं स्वाहा घं घं स्वाहा डं डं स्वाहा चं चं स्वाहा छं छं स्वाहा जं जं स्वाहा झं झं स्वाहा त्रं त्रं स्वाहा टं टं स्वाहा ठं ठं स्वाहा डं डं स्वाहा ढं ढं स्वाहा नं नं स्वाहा तं तं स्वाहा थं थं स्वाहा। दं दं स्वाहा, धं धं स्वाहा, नं नं स्वाहा, पं पं स्वाहा, फं फं स्वाहा, बं बं स्वाहा, भं भं स्वाहा, मं मं स्वाहा, यं यं स्वाहा, रं रं स्वाहा, लं लं स्वाहा, वं वं स्वाहा, शं शं स्वाहा, शं शं स्वाहा, सं सं स्वाहा, हं हं स्वाहा, क्षं क्षं स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ लेशाय स्वाहा। गणेश्वराय स्वाहा। ॐ दुर्गे महाशक्तिकभूतप्रेतपिशाच राक्षसा ब्रह्मराक्षस सर्ववेताल वृष्टिकादिविभिन्न विनाशाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रं स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रों क्रः स्वाहा। ब्रं ब्रह्मणे स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। विं विष्णवे स्वाहा। शिं शिवाय स्वाहा। सुं सूर्याय स्वाहा। सौं सोमाय स्वाहा। मं मङ्गलाय स्वाहा। बुं बुधाय स्वाहा। ब्रुं बृहस्पतये स्वाहा। शुं शुक्राय स्वाहा। हं शनैश्चराय स्वाहा। रां राहवे स्वाहा। कें केतवे स्वाहा। महाशान्तिकभूतप्रेतपिशाच राक्ष ब्रह्मराक्षस वेताल भ्रष्टकभयविनाशाय स्वाहा। सिन्ध सिन्धु सिंहशार्दूल गजेन्द्रग्रहान् व्याघ्रादि मृगान् बध्नामि स्वाहा। शस्त्रं बध्नामि स्वाहा। अस्त्रं बध्नामि स्वाहा। आशां बध्नामि स्वाहा। सर्व बध्नामि स्वाहा। सर्वजन्तून् बध्नामि स्वाहा। बन्ध बन्ध मोचनं कुरु कुरु स्वाहा। ॐ नमो भगवते रुद्राय महेन्द्राति रुद्रावताराय हेमवर्णं वज्रहस्तं परिवारसहितं इन्द्रदेवाधिपति इन्द्रमण्डलं बध्नामि स्वाहा। ॐ ऐन्द्रमण्डलबन्धबन्ध रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय आग्नेयदिशायां मार्जाररूढं शक्तिहस्तं परिवारसहितं दिग्देवताधिपतिमग्निमण्डलं बध्नामि स्वाहा। ॐ अग्निमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ नमो भगवते रुद्राय दक्षिणदिशायां महिषासुररुणं कृष्णवर्णं दण्डहस्तं परिवारसहित दिग्देवताधिपतिं यममण्डलं बध्नामि स्वाहा। ॐ यममण्डलं बध्न बध्न रक्ष माचल माचल माक्रम्य माक्रम्य। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ नमो भैरवाय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो गणेश्वराय स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वरुणमण्डल बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं क्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं वाग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायव्यमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वः। ॐ क्रां ग्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं दिग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां ग्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। ॐ अग्नेयदिशायां कूर्मारूढं लोकभाण्डं परिगजतहस्तं परिवारसहितं दिग्देवताधिपतिं पातालमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। पातालमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां ग्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। ॐ दुर्गे महाशान्तिकभूतप्रेतपिशाच राक्षस वेतालवृष्टिकादिभिः विनाशाय स्वाहा। पूर्वदिशायां वज्रमैकनाम राक्षस्य वज्रकस्यादि कोटिसहस्रपिशाच दिशाबन्धनं स्वाहा। अस्त्राय फट स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। आग्नेयदिशायाम् अग्निज्वालो नाम राक्षस्य एताग्निज्वालातिष्ठादि कोटिसहस्रपिशाच दिशं बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोकी नाम राक्षस्तैका पिङ्गलाषाष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋत्यदिशायां प्रेतारूढं खड्गहस्तं परिवारसहितं दिग्देवताधिपतिं नैऋत्यमण्डलं बध्नामि स्वाहा। ॐ नैऋत्यमण्डलं बध्न बध्न रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। पश्चिमदिशायां मकाररूढं पाशहस्तं परिवारसहितं दिग्देवताधिपतिं वरुणमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुं दुर्गाय नमः स्वाहा। वरुणमण्डलं बध्न बन्ध रक्ष रक्ष माचल माचल्य माक्रम्य। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां ग्रीं ग्रूं क्रैं क्रूं क्रः स्वाहा। ॐ वायव्यदिशायां मृगारूढं धनुर्हस्तं परिवारसहितं दिग्देवताधिपतिं वायव्यमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ वायवण्डलं बध्नबन्ध रक्ष रक्ष माचल माचल्य माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। ॐ उत्तरदिशायां यक्षारूढं मदाहस्तं परिवारसहितं वाग्देवताधिपतिं कुबेरमण्डलं बध्नामि स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ भैरवाय नमः स्वाहा। ॐ गणेश्वराय नमः स्वाहा। ॐ दुर्गाय नमः स्वाहा। ॐ कुबेरमण्डलं बन्ध बन्ध रक्ष रक्ष माचल माचल माक्रम्य स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रूं ह्रः स्वाहा। ॐ क्रां क्रीं ग्रूं क्रैं ग्रूं क्रः स्वाहा। ॐ अग्नेयदिशाग्निज्वालो नाम राक्षस्य अग्निज्वालस्य कोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ दक्षिणदिशायां पिङ्गलोको नाम राक्षस्य पिङ्गलस्य दशकोटिसहस्रपिशाचस्य दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नैऋत्यदिशायां मरीचिको नाम राक्षसस्य मारिकष्ट्या दशकोटिसहस्रस्य पिशाच दिशां बध्नामि स्वाहा। ॐ अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ पश्चिमदिशायां मकरो नाम राक्षस्य मकरस्यादिकोटिसहस्रपिशाच दिशायां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ वायव्यदिशायां तक्षको नाम राक्षस्य तक्षकस्य कोटिसहस्रपिशाच दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ उत्तरदिशायां महाभीमो नाम राक्षस्य भीमस्यादशकोटिसहस्रश पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ ईशान्यदिशायां भैरवो नाम राक्षस्य दोटिसहस्रस्य पिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ ब्रह्मदिशायां ब्रह्मरूपो नाम राक्षस्य ब्रह्मरूपस्या कोटिसहस्रपिशाचस्य दिशां बध्नामि स्वाहा। अस्त्राय फट् स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ नमो भगवते रुद्राय स्वाहा। ॐ गणेश्वराय स्वाहा। ॐ दुर्गाय स्वाहा। ॐ नमो महाशक्ति भूतप्रेतपिशाच राक्षस ब्रह्म राक्षस वेताल वृष्टक भय विनाशाय स्वाहा। ॐ शिखाया मे क्लीं ब्रह्माणि रक्षतु। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। शिरो मे रक्षतु महेश्वरी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ भुजो रक्षतु सर्वाणि। ॐ ह्रां ह्रीं व्रीं क्लीं क्षौं हुं फट् स्वाहा। ॐ उदरे रक्षतु रुद्राणि। ॐ ह्रां ह्रीं ह्रूं व्लीं क्षौं हुं फट् स्वाहा। ॐ जङ्घे रक्षतु नारसिंही। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ पादौ रक्षतु महालक्ष्मी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। ॐ सर्वाङ्गे रक्षतु सुन्दरी। ॐ ह्रां ह्रीं व्रीं व्लीं क्षौं हुं फट् स्वाहा। परिणामे महाविद्या महादेवस्य सन्निधौ एकविंशतिवारं वा पठित्वा सिद्धिमाप्नुयात्। स्त्रियो वा पुरुषो वापि पापं भस्म समाचरेत्। दुष्टानां मारणं चैव सर्वग्रहनिवारणं। सर्वकार्येषु सिद्धिः स्यात् प्रेषशान्तिर्विशेषतः। ॐ विशेषता ॐ नमः इति।